संस्कृत भारती उत्तरांचलस्य आमुखपटले भवतां सर्वेषां स्वागतम्। अद्य योगदर्शनस्य चतुर्थे पादे प्रवेशं कुर्मः। चतुर्थः पादः कैवल्यपादः। तत्र प्रथमं सूत्रम् अस्ति जन्मौषधी मंत्र तपः समाधिजाः सिद्धयः। सिद्धयः कथं लभ्यन्ते एतद् विषये उक्तमस्ति। जन्म औषधि मंत्र तपः समाधिजाः। जन्मजाः औषधिजाः मंत्रजाः तपःजा समाधिजाः एवं पंच प्रकारकाः सिद्धयः उक्ताः सन्ति। तत्र जन्मजाः इति नाम पूर्वजन्मसु अस्माभिः योगिना यदि उत्तमानि कार्याणि कृतानि भवन्ति, योगमार्गे स प्रवृत्तः भवति, तदा अस्मिन् जन्मनि पूर्वजन्मनां संस्कारः भवति। श्रीमद्भगवद्गीतायामपि षष्ठे अध्याये वदति यत् यदि योगभ्रष्टः अस्ति सः श्रीमतां शुचीनां गृहे जन्म प्राप्नोति अथवा योगिनाम कुले भवति। योगिनामेव कुले भवति धीमताम् इति वदति। बुद्धिमतां योगिनां कुले तस्य जन्म भवति। अनन्तरं तस्मिन् जन्मनि पौर्वदेहिकं ये संस्काराः पौर्वदेहिकाः संस्काराः सन्ति ते पुनः जागृता भवन्ति। कदा भवन्ति ते संस्काराः जागृताः उद्बुद्धाः यदा अस्मिन् जन्मनि तत्र संस्कार उत्प्रेरकं कार्यं योगी करोति तदा शीघ्रं सिद्धयः भवन्ति। एवं जन्मजाः सिद्धयः सन्ति। पूर्वजन्मसु योगमार्गे प्रवृत्ति जाता अस्ति। पूर्वजन्मसु योगस्य अनुष्ठानं कृतम् अस्ति। तदा अस्मिन् जन्मनि तस्य प्रभावः भवति। शीघ्रं सिद्धयः भवन्ति इति जन्मजाः सिद्धयः सन्ति। औषधिजाः काश्चन सिद्धयः सन्ति। भिन्न भिन्न यथा कायसम्पत्ति इत्यादि सिद्धयः उक्ताः सन्ति। तादृशः सिद्धयः औषधिजाः भवन्ति। कायकल्प इत्यादिकं वदन्ति। तथा औषधीनां प्रभावेन अपि बहुविध सिद्धयः भवन्ति। ताः तु औषधिजाः सिद्धयः। कायकल्प इत्यादिकम् अस्ति तत्र औषधिजाः। रसायनम् अस्ति अन्यत् अस्ति। तृतीयमस्ति मंत्रजाः सिद्धयः। मंत्र विषये उक्तमस्ति मंत्रे तीर्थे द्विजे देवे यस्य यादृशी भावना सिद्धिर्भवति तादृशी। तो मंत्र विषय की यदि उत्तमा भावना अस्ति तस्य अनुष्ठानं विधिपूर्वकं यदा कश्चित् जनः करोति तर्हि सः सिद्धिं प्राप्नोति। एवं मंत्रजाः सिद्धयः सन्ति। तपःजाः सिद्धयः सन्ति। तपसः आचरणं करोति। द्वन्द्वेभ्यः सः विचलितः न भवति। तथा च शारीरिकं मानसिकं वाचिकं यदा तपसः आचरणं करोति तदा तस्य अपि सिद्धि प्राप्ति भवति। अनन्तरं समाधिजाः सिद्धयः पूर्वपादे विभूतिपादे विस्तरेण वर्णिताः सन्ति। एवं पंचविधाः सिद्धयः सन्ति।
जन्मौषधि मंत्र तपः समाधिजाः सिद्धयः। अग्रिमं सूत्रं वदति जात्यंतर परिणामः प्रकृत्या पुरात्। जात्यंतर परिणामः भवति अस्मिन् यदा सिद्धि भवति तदा महत् परिवर्तनं भवति। सामान्यं परिवर्तनं तु सामान्यकार्येण भवति, यथा अवस्था परिवर्तनं, यथा बाल्ये न्यूनबलम् अस्ति, यौवने अधिकं बलम् अस्ति, सामान्येषु अपि भवति। तत्र तपसः आवश्यकता नास्ति। यदि न अपि आचरति तपः तदापि तस्य शरीरे यौवने किञ्चित् बलम् आयाति एव। तादृशः स्वाभाविक परिणामाः ये सन्ति तेषां चर्चा न कृता अस्ति अत्र तु जात्यंतर परिणामः नाम यथा परिवर्तनमेव भवेत्। सामान्य व्यवहारे अपि वयं वदामः अरे भवतः तु सर्वम् आमूलाग्र परिवर्तनं जातमस्ति, तथा अरे तस्मिन् तु महत् परिवर्तनम् आगतम् अस्ति, न दृश्यते एव, सः एव अस्ति वा एषः पूर्ववर्ती एव, इदानीं तु सः भिन्न एव दृश्यते। तादृश जात्यंतर परिणामः। सः परिणामः कथम् आयाति? प्रकृत्या पुरात्। प्रकृतौ एव यानि तत्त्वानि सन्ति पोषकानि तेषाम् अपूर्णात् तत्र परिवर्तनम् आयाति। जात्यंतर परिणामः, जात्यंतर परिवर्तनं भवति। तादृश परिणामः प्रकृति अपूरात्। प्रकृतेः प्रकृतौ एव यानि तत्त्वानि सन्ति तानि पूरितानि भवन्ति, तेषां कारणतः जात्यंतर परिणामः आगच्छति इति वदति। अग्रिमं सूत्रम् इतोपि एतत् विषयम् इतोपि स्पष्टं करोति। तत्र वदति निमित्तम् अप्रयोजकं प्रकृतीनां वर्णभेदस्तु ततः क्षेत्रिकवत्। अस्मिन् सूत्रे भगवान् सूत्रकारः वदति निमित्तम् अप्रयोजकं प्रकृतीनां कथं? क्षेत्रिकवत्। यथा कश्चित् कृषिकः अस्ति, सः कृषिकार्यं करोति, कृषिकार्यं करोति तदा सः प्रत्येकं पादपे जलं तस्य अन्तः न पूरयति। यथा सूची औषधेन वयम् औषधं पूरयामः शरीरे, तथा स क्षेत्रिक यः कृषिकः अस्ति स तथा न करोति। अथवा उर्वरकं स स्थापयति तर्हि उर्वरकं प्रत्येकस्मिन् पादपे तस्य अन्तः पूरयति इति नास्ति। सः तु जलस्य व्यवस्थां करोति, सेचनं करोति, पादपः स्वयमेव तस्य आकर्षणं करोति। अथवा उर्वरकं स्थापयति सः, यावत् आवश्यकम् अस्ति तावत् स्थापयति, अनन्तरं पादपः स्वयमेव तत् सर्वं स्वीकरोति। तथा सः तु व्यवस्थां करोति। तथा वदति प्रकृति आपूर्णं यत् भवति जात्यंतर निमित्तम् अस्माकं सिद्धि प्राप्ति निमित्तं प्रकृतितः यत्किमपि ग्रहणं करणीयमस्ति तत्सर्वं निमित्तं तस्मिन् कार्ये अप्रयोजकमस्ति। निमित्तकारणतः तत्र पूरितं न भवति। तर्हि निमित्तानां प्रयोजनं किम् अस्ति? यदि अस्मिन् कार्ये निमित्तम् अप्रयोजकम् अस्ति, जन्म औषधि मंत्र तपः इत्यादिकं समाधेति, एतत् सर्वं यदि अप्रयोजकम् अस्ति तर्हि तस्य अन्यत् प्रयोजनं किम् अस्ति? किमर्थं तपः आचरणीयं? किमर्थं समाधि अभ्यासः करणीयः अस्ति? तदा वदति वर्णभेदः। तस्य बहिः यत् आवरणम् आगतम् अस्ति तस्य भेदनं करोति। यथा कृषिकः वर्णस्य भेदं करोति, सः तु
अन्यत् यत् कुत्रिणम् अस्ति तस्य उत्पाटनं करोति, ततः जलं सम्यक्तया तत्र पर्यन्तम् आगच्छेत् तस्य व्यवस्थां करोति, एतादृशं सः कार्यं करोति। तादृशमेव प्रकृत्या पूर्णे यत् आवरणम् आगतमस्ति बाधां जनयति, तस्य आवरणस्य विच्छेदः भवति प्रयोजनानां कारणतः। नाम तप समाधि इत्यादि अभ्यासं कुर्मः, तेन प्रकृत्या पूर्णे या बाधा जाता अस्ति तस्य भेदनं भवति, तस्य विच्छेदः भवति। एवं वदति निमित्तम् अप्रयोजकं प्रकृतीनां वर्णभेदस्तु ततः क्षेत्रिकवत्। यथा कृषिकः कार्यं करोति तथैव एतानि निमित्तानि अस्माकं सिद्धिनिमित्तं कार्याणि कुर्वन्ति। अग्रिमं सूत्रं वदति निर्माणचित्तान्यस्मिता मात्रात्। तत्र यत् परिवर्तनं भवति, परिवर्तनं विविधेषु स्तरेषु अस्ति। अस्माकं शरीरे अपि परिणामः भवति, अस्माकं चित्ते अपि परिणामाः भवन्ति। पूर्वसूत्रे चित्तस्य परिणामः उक्तः अस्ति। व्युत्थानता निरोध स्थिति, निरोधता समाधि स्थिति तथा एकाग्रता स्थिति। एवं चित्तस्य निर्माणं भवति। चित्तस्य निर्माणं भवति तस्य अर्थः केचन चिन्तयन्ति, केचन वदन्ति यत् अन्यचित्तस्य निर्माणं भवति। यथा मम चित्तम् अत्र अस्ति तर्हि अन्यस्मिन् स्थाने अपि भिन्नचित्तस्य निर्माणं भवति। तत् विषये तु चिन्तनीयमस्ति, भवति न भवति वयं वक्तुं न शक्नुमः। परन्तु चित्तस्य एषः परिणामः भवति, चित्तं परिणतं भवति इति अस्ति। निर्माणचित्तानि अस्मितामात्रात्। तत्र अस्मिता कारणतः चित्तम् अस्ति, ततः एतेषां निर्माणं नाम एतेषां परिणमनं भवति। चित्तम् अस्मिता कारणतः अस्ति। यदा उपादानकारणविषये वयं चिन्तयामः तदा प्रकृतेः महत् अस्ति, महतः अहङ्कारः अस्ति, अहङ्कारः एव अस्मिता अस्ति। अहङ्कारात् त्रयाणां गुणानां तत्र उत्पत्तिः अस्ति। अहङ्कारः एव त्रिविधरूपेण परिवर्तितं भवति, नाम तस्य त्रिविधरूपाणि सन्ति। तदेव चित्तमस्ति अस्माकं शरीरे। एवं चित्तं तो निर्माणचित्तानि अस्मिता मात्रात्, तस्य अस्तित्वम् अस्ति, तस्य अस्मिता अस्ति, तत एव तस्य परिणमनं भवति इति उक्तः। अग्रिमे सूत्रे वदति प्रवृत्तिभेदे प्रयोजकं चित्तम् एकम् अनेकेषाम्। अनेक चित्तानि सन्ति। अत्र एवं प्रतीयते यत् चित्तस्य सर्वदा समाना स्थितिः न तिष्ठति। व्युत्थान दशायां यदा चित्तं भवति तर्हि अनेकमुखं भवति, ततः परिणमनं भवति निरोधचित्ते, तदा अनेकविध प्रवृत्तयः अंतर्मुखे भवन्ति, निरुद्धा भवन्ति। अनन्तरं ततः समाधिचित्तं भवति, तद् एकाग्रतायाः आरम्भः भवति। परन्तु सर्वदा एव निरुद्धं न तिष्ठति चित्तं। तस्मिन् समये व्युत्थानस्य अपि संस्काराः तिष्ठन्ति एव तत्र, तेषां क्षयः जायमानः अस्ति, निरोधस्य उदयः जायमानः अस्ति। तत्र अपि
भिन्न भिन्न प्रवृत्तयः जायमाना सन्ति। तदवति अनेकेषां तत्र चित्तानां प्रयोजकं तु चित्तम् एकमेव अस्ति, एकमेव चित्तम् अस्ति, तत्रैव भिन्न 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 परिणामाः तत्र जायमाना सन्ति, तस्मात् अनेक चित्तानि एव अनुभूयन्ते। एवं प्रवृत्तिभेदे प्रयोजकं चित्तम् अनेकेषां, तत्र भिन्न भिन्न प्रवृत्तयः सन्ति, विविधाः प्रवृत्तयः सन्ति, एका द्वितीया तृतीया प्रवृत्तयः सन्ति, तर्हि भिन्नं चित्तम् अस्ति इति निर्माणचित्तानि इति प्रतीति भवति। परन्तु तत्र तु एकमेव चित्तम्, अनेकेषां प्रयोजकं तु एकमेव अस्ति चित्तम् अस्माकम्। अग्रिमं सूत्रम् इतोपि स्पष्टं करोति। इतो पूर्ववर्तीनां पञ्चसूत्राणां स्पष्टता, चतुर्णां सूत्राणां स्पष्टता अग्रिमे सूत्रे इतोपि कृता अस्ति। तदवति तत्र ध्यानजं अनाशयं, तत्र तेषु चित्तेषु ध्यानजं चित्तम् अनाशयं भवति। इतः पूर्वं चर्चा जाता, सिद्धयाः भवन्ति, पञ्चविधाः सन्ति। तत्र पञ्चविध सिद्धयाः सन्ति, तत्र चित्तस्यापि सा स्थितिः भवति, यादृशी वृत्तिः भवति, तत्र चित्तमपि अस्ति। अनन्तरं समाधिजं चित्तं यत् अस्ति, समाधिजा सिद्धिः अस्ति, तस्याम् अवस्थायाम् अस्माकं चित्तस्य या स्थितिः अस्ति तस्य वर्णनं कृतमस्ति ध्यानजं चित्तम्। ध्यानावस्थायाम् अस्माकं चित्तस्य यादृशं परिणमनं जातमस्ति तत् ध्यानजं चित्तमस्ति। तत् चित्तम् अनाशयम्। अन्यासु अवस्थासु अस्माकं कर्मसु प्रवृत्ति भवति। यदा कर्माणि कुर्मः तदा कर्मणाम् आशयः नाम तेषां संस्कारः चित्ते तिष्ठति। तस्मात् साशयं चित्तं तदस्ति। ध्यानजं चित्तमस्ति, तत्र अन्ये सर्वे विषयाः क्रमशः क्रमशः निवृत्ताः सन्ति। तर्हि ध्यानजं चित्तं यत् निर्मितमस्ति सिद्धिनिमित्तं, तत्र कर्मणाम् आशयः नास्ति, तस्मात् तच्चित्तम् अनाशयम् अस्ति। एवं ध्यानजं चित्तम् अनाशयं भवति। तत्र कर्मणां संस्कारः तेषां प्रभावः नास्ति, ततः मुक्ताः भवन्ति योगिनः। एवं ध्यानजं चित्तम् अनाशयम्। आशय इति कर्मणां चित्ते यः संस्कारः तिष्ठति तस्य नाम आशय। अग्रे कर्मणां विषये उक्तमस्ति कथं योगिनां कर्म भवति। तत्र सूत्रकारः वदति कर्मा शुक्ला कृष्णं योगिनस्त्रिविधम् इतरेषाम्। योगिनः कर्म अशुक्ला कृष्णम् अस्ति। अशुक्ला कृष्णम् त्रिविधम् इतरेषाम्, अन्येषां ये इतरजनाः सन्ति, योगिनः न सन्ति, तेषां कर्म त्रिविधम् अस्ति। कथमस्ति त्रिविधं? कथमस्ति अशुक्ला कृष्णं? त्रिविधम् अस्ति सामान्यजनानां। योगिभ्यः इतरे जनाः ये सन्ति तेषां केषाञ्चित् शुक्लकर्म अस्ति। शुक्लं नाम शुद्धं कर्म अस्ति। उत्तमानि कर्माणि पुण्यकर्माणि यानी वयं वदामः तथा शुक्लकर्म। अन्येषां कृष्णकर्माणि, कृष्णं नाम येषां विपरीतकर्माणि पापकर्माणि, तो तेषां गणना कृष्णकर्मसु। अनन्तरं तृतीयविधम् अस्ति मिश्रितं, शुक्लकृष्णमिश्रितं।
तत्र कतिचन पुण्यकर्माणि कतिचन पापकर्माणि एवं त्रिविध कर्म भवति। इतरेषां पुण्यकर्म भवति, पापकर्म भवति, मिश्रितं कर्म भवति, शुक्लकृष्ण मिश्रितं। परन्तु योगिनः इति एकवचने उक्तं, योगिनः कर्म अशुक्ल अकृष्णं भवति। तत्र शुक्लमपि नास्ति कृष्णमपि नास्ति, पुण्यं पापं च रहितम् अस्ति। तस्य अर्थः अस्ति तादृशं कर्म करोति यस्य पापफलमपि नास्ति पुण्यमपि नास्ति, तस्मात् ततः कर्म विमुक्ति। गीतायां वदति योगः कर्मसु कौशलं, तादृशं कर्म अस्ति योगः। तर्हि योगिनः कर्म अशुक्ल अकृष्णं भवति, अन्येषां तु त्रिविधं भवति। अग्रिमे सूत्रे वदति ततस्तद्विपाकानुगुणानामेवाभिव्यक्तिर्वासनानां ततः परं यदा त्रिविधानि कर्माणि कश्चित् जनः करोति ततः तद्विपाकानुगुणानामेवाभिव्यक्ति वासनानां ततः तस्य कर्मणः विपाक अनुगुणम् एव वासनानाम् अभिव्यक्ति भवति। यदा कश्चित् पुण्यकार्यं करोति, पुण्यं कर्म करोति, शुक्लकर्म करोति, तर्हि तस्य यदा विपाकः भवति, तात्कालिकं फलम् एकं, दीर्घकालिकं फलं द्वितीयमस्ति। तस्य यदा विपाकः भवति तस्य फलस्य फलदानस्य समयः आगच्छति, तदा तादृशी एव वासना उत्पन्ना भवति। पुण्यकर्मणः यदा विपाकः भवति तर्हि उत्तमाः वासना, शुभकार्यं कर्तुं वासना उत्पन्ना भवन्ति। यदा अपुण्यकार्याणां विपाकः आयाति तदा विपरीतानि कार्याणि कर्तुम् एव वासनाः उद्भूताः भवन्ति, जागृताः भवन्ति। अवश्यः अपि जीवः तादृशानि कार्याणि कर्तुं प्रवृत्तः भवति। एवं तद्विपाकानुगुणानामेव अभिव्यक्तिर्वासनानां, वासनानां तदा तदा तादृशी अभिव्यक्ति भवति। अग्रिमे सूत्रे वदति जातिदेशकालव्यवहितानाम् अपि अनन्तर्यं स्मृतिसंस्कारयोः एकरूपत्वात्। एतानि कर्माणि यदा फलं यच्छन्ति तदा जातिदेशकाल व्यवधानम् आयाति। जातिदेशकाल व्यवधानं नाम जातीनां जन्म। कस्यचित् कर्मणः विपाककालः अस्मिन् जन्मनि आगच्छति, कस्यचित् विपाककालः आगामिनि जन्मनि आगच्छति, कस्यचित् विपाककालः 5 जन्मनाम् अनन्तरम् आगच्छति। पिशा वदति यदा कर्मणां विपाककालः अस्ति तर्हि तत्र जातिव्यवधानं बाधां न जनयति। अस्मिन् जन्मनि अस्माकं जन्म एकरूपेण अभवत्, आगामिनि जन्मनि भिन्नरूपेण जन्म अभवत्, तदा यः विपाककालः तस्य भोगः अस्माभिः भुक्तः। ततः अग्रिमे जन्मनि कस्यचित् अन्यस्य कर्मणः विपाककालः आगतः, तर्हि तत्र मध्यजन्मनः द्वितीयजन्मनः व्यवधानं न भवति। तत्र विपाकनिमित्तं तस्य समस्या नास्ति, तावत्पर्यन्तं किमपि विस्मरणं जातं, तादृशी स्थितिः न आयाति। तथा च
व्यवधानमपि तत्र बाधां न जनयति। देशजन्म नाम इदानीम् अस्मिन् देशे अस्माकं जन्म जातमस्ति, कदाचित् अनन्तरकाले भिन्नदेशे अस्माकं जन्म भवति, तदापि विपाकनिमित्तं तत्र व्यवधानं न भवति। तस्मिन्नेव स्थाने तादृशे एव देशे तस्य फलम् आयाति। तथा च कालः, कालस्यापि तादृशी एव स्थितिः अस्ति, तत्रापि व्यवधानं न आयाति। यदा समयः दीर्घकालः अतीतः तावत्पर्यन्तं तस्य तु इदानीं कर्मणः आशयः नष्टः जातः स्यात् इति न भवति, नष्टं न भवति इति वदति। तो तेषाम् अनन्तर्यम्, अनन्तर्यं नाम अन्तरं न आयाति, व्यवधानं न भवति। कथं? स्मृति संस्कारयोरेव एकरूपत्वात्। स्मृति तथा च संस्कारयोः एकरूपता भवति, तेषां रूपम् एकमेव भवति। तस्मात् एतेषां मध्ये व्यवधानं न आयाति। एतस्य विषयेषु किञ्चित् इतोपि चर्चां कुर्मः, विचारयामः। अद्य वयं कैवल्यपादे पठितवन्तः पञ्चविधा सिद्धयः उक्ताः सन्ति। तत्र पञ्चविधः सिद्धयः सन्ति। तत्र वदति यदा जात्यन्तर परिणामः भवति तत् तु प्रकृत्याः अपूरात् भवति, प्रकृत्याः तत्त्वानि तत्र अपूरितानि भवन्ति, तदा एताः सिद्धयः प्राप्ताः भवन्ति, तदा एते जात्यन्तर परिणामाः भवन्ति। तद् वदति। अस्मिन् सूत्रे केचन अन्य अंशाः अपि सन्ति। भिन्न भिन्न योगिनां यदा चरितं वयं पश्यामः अथवा योग संबद्ध व्याख्याग्रन्थेषु वयं पश्यामः, तदा शरीरं भिन्नरूपेण भवति, अथवा सः योगी कुत्रचित् अन्यत्र प्रकटितः, अथवा भिन्नरूपेण सः आत्मानं परिवर्तितवान्, एतादृशमपि अस्ति। विशेषतया योगी कथामृतम् इति यत् अस्ति, परमहंस योगानंद महाराजानां चरितमस्ति। तत्र हिमालयस्थानां विशिष्टानां योगिनां विषये विवरणं भवति, अथवा हिमालयस्थानां योगिनां विषये बहुविध श्रूयते, बहुविध अनुश्रुतयः अपि सन्ति, केषाञ्चित् अनुभवाः अपि सन्ति। तत्र तु भिन्नदेहं प्राप्तवन्तः, तथा एतस्य अर्थः करणीयः वा न करणीयः वा इति तु योगमार्गे ये आचरणशीलाः सन्ति ते एव वक्तुं शक्नुवन्ति। तो जात्यन्तरपरिणामः तस्मिन् सन्दर्भे अपि एतत् सूत्रं तु घटितं भवति एव, तदा प्रकृति आपूरात् भवति। यथा योगीराज लाहिड़ी महाशय तस्य विषये बहुविध वर्णनम् आयाति। यदा हिमालये महावतार बाबा महोदयेन सह तस्य मेलनं जातं, तदा सः एवं किमपि तस्य शिष्यः एतेषां कृते एकं भवनं भिन्न भिन्न पदार्थानां रचनां कृतवन्तः इत्यादिकं तत्र वर्णनम् अस्ति। तत्र एवं तत्सर्वं प्रकृति आपूरात्। कथं प्रकृति आपूरात्? प्रकृतौ तु सर्वं सर्वदा अस्ति एव, वयं तस्य संग्रहणं तेन क्रमेण कर्तुं न शक्नुमः, तस्मात् अस्माकं कृते तत्सर्वं चमत्कारः भवति। परन्तु ये कर्तुं समर्थाः यदि भवन्ति तर्हि तेषां कृते तत् कार्यमपि सामान्यकार्यम् एवं वदति। तदवति
योगिनां तु निमित्तम् अप्रयोजकम् अस्ति। कथं क्षेत्रिकवत् प्रकृति आपूर्णं भवति। यथा क्षेत्रिकः कृषकः सर्वेषु पादपेषु सूची औषधवत् तत्र जलम् इत्यादिकम् उर्वरकं न पूरयति, स तु आवरणानां ततः निस्सारणं करोति। तथैव एतानि निमित्तानि सन्ति, तानि अपि अस्माकम् आवरणानां निस्सारणं कुर्वन्ति, तदा अस्माकं जात्यन्तर परिणामः भवति। निर्माणचित्तानि तु अस्मिता मात्र कारणतः भवति। अस्माकं चित्तम् अस्ति, चित्तस्य अस्मिता अस्ति, तत्र एव विभिन्नरूपेण परिणमनं भवति चित्तस्य, तस्य नामेव निर्माणचित्तम्। तो एकमेव चित्तम् अस्ति, तदा यदा भिन्नभिन्नप्रवृत्तयः भवन्ति तदा एकमेव एतदेव चित्तं प्रयोजकं भवति। सर्वेषां चित्तानां प्रयोजकम् एकमेव चित्तं भवति। तत्रापि ध्यानजं चित्तम् अनाशयं भवति, तत्र कर्मणाम् आशयः न भवति। अन्यासु अवस्थासु तु कर्मणाम् आशयः भवति। मंत्र औषधि इत्यादीनां द्वारा सिद्धयः प्राप्ता भवन्ति, परन्तु कर्माशय तिष्ठति। कर्माणि अन्येषां तु त्रिविधानि सन्ति, पुण्य पाप मिश्रितं। तथा च योगिनाम् अशुक्ल अकृष्ण कर्म अस्ति, तत्र पाप पुण्य रहितम् अस्ति, बन्धनकारकं तद् नास्ति। यदा समय भवति तदा कर्मणां विपाकः भवति। तत्र तु यादृश विपाकः भवति तादृश्यः एव वासनाः तस्मिन् समये उत्पन्नाः भवन्ति। विपाक निमित्तम जाति देश कालस्य च व्यवधानं नास्ति। ते तु यदा तेषां कालः आगच्छति, विपाकस्य यदा कालः आगच्छति तदा प्रकटिताः भवन्ति एव वासनाः इति अस्मिन् सूत्रे उक्तमस्ति। अद्य एतावदेव उक्त्वा विरमामः। मन्त्रं वदामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति।